சங்கல்பிச்சண்டி. பக்தர்கள் எல்லாருமே உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாரோடைய நாமதேய நட்சத்திரம் మనసుலயே సంకల్పత பண்ணுங்கோ. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని ఆచరించండి. సంకల్ప విధానం రాని వారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. సంకల్ప విధానం தெரிஞ்சவா సంకల్పత பண்ணுங்கோ. సంకల్ప విధానం தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवांछता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु। गोविंद। पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मां शुक्रेण देवदीज्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि
अग्ने विदुतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्तिस्तनुवो वीतपृष्ठाः तया मदन्तस्तधमाज्येषु वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनादो वादप्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः ततावरे यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतकं रसं सर्वगं सबोधमश्नाति सदिदं मादरिष्वना पावमानीर्य अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्य यनीः सुदुघाहि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्य यनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सुतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः विश्वाहावतनाहारादिः तद् अग्निः आहा तत् वो सोमः आहा बृहस्पतिः सविता तद् मे आहा पूषा अधात् सुकृतस्येति सुकृतस्य लोके यद् अक्रन्दः प्रथमं जायमानः उद्यन्नित्यतो यन् समुद्रः उत वा पुरीषात् सेनस्य वक्षा हरिणस्य बाहो इति उपस्तुतमित्युपस्तुतं जनिमा तत् ते अर्वन् अपां पृष्ठम् असि योनिः अग्नेः समुद्रम् अभितः पिन्वमानं वर्धमानं महः येति च पुष्करं दिवः मात्रया वरिणा प्रथस्व ब्रह्मजज्ञानं प्रथमं पुरस्ताद् वीति सीमतः सुरुच इति सुरुचः वेनः आवहासः बुद्धिया आह उपमा इत्युपमाः अस्य विष्ठा इति वित्साः
सतः च योनिम् असतः च विवः हिरण्यगर्भ इति हिरण्यगर्भः समिति अवर्तत अग्रे भूतस्य जातः पतिः एकः आसीत् सः दाधार पृथिवीं द्याम् उत इमां कस्मै देवाय अभिषा विधेम द्रप्सः जस्कन्द पृथिवीम् अन्विति द्याम् इमं च योनिम् अन्विति यः च पूर्वः तृतीयं योनिम् अन्विति सञ्चरन्तमिति संचरन्तं द्रप्सं जुहोमि अन्विति सप्त होत्राः नमः अस्तु सर्पेभ्यः एके च पृथिवीम् अनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यः नमः ये अधः रोचने दिवः ये वा सूर्यस्य रश्मिषु येषाम् अप्सित्यपसु सदः कृतं तेभ्यः सर्पेभ्यः नमः याः ऋषवः यातु धानानामिति यातु धानानां ये वा वनस्पतीन् अनु एव अवटेषु सेरदे तेभ्यः सर्पेभ्यः नमः ध्रुवा असि धरुणा अस्तृता विश्वकर्मणेति विश्वकर्मणा सुकृतेति सुकृता मा त्वा समुद्रः उदिति वधीत् मा सुपर्णैति सुपर्णः अव्यथमाना पृथिवीं दृगम्ह प्रजापतिरिति प्रजापतिः त्वा आसादयतु पृथिव्याः पृष्ठे यजस्वतीं प्रथस्वतीं रथः असि पृथिवी असि भूः असि भूमिः असि अदितिः असि विश्वधाया इति विश्वधायाः विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छ पृथिवीं दृगम्ह पृथिवीं मा हिगुंसीः विश्वस्मै प्राणायेति प्राणाय वानायेत्यपानाय व्यानायेति वि अनाय उदानायेत्युतो अनाय प्रतिष्ठाय इति प्रति सायै चरित्राय अग्निः त्वा अभीति पातो मह्या स्वस्त्या छत्तिषा सन्तमेनेति सन्तमेन दया देवदया अङ्गिरस्वद् ध्रुवा सीता काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्तीति प्ररोहन्ति परुषः परुष इति परुषः परुषः परि देवानहादोर्वे प्रेति तनो सहस्रेण सतेन च या सतेन प्रतनोषीति प्रतनोषि सहस्रेण विरोहसीति विरोहसि तस्याः ते देवी इष्टके विधेम हविषा वयम् अषाढा असि सहमाना सहस्व अराधीः सहस्व अराधीयतः सहस्ववर्धनाः सहस्ववर्धन्यतः सहस्रवीर्येति सहस्रवीर्या असि सा महाजुन्व मधुवादाः हृदायत इत्यर्थ यते मधुक्षरन्ति सिन्धवः माध्वीः नाः सन्तु ओषधीः मधुनग्धम् उत उषसि मधुमदिति मधुमत् पार्थिवं रजः मधुजौः अस्तु नाः पिता मधुमानिति मधुमान् नाः वनस्पतिः मधुमानिति मधुमान् अस्तु सूर्यः माध्वीः गावः हवन्तु नः महीद्यौः पृथिवी च नः इमं यज्ञं विमिक्षतां विवृतां नः भरीमभिरिति भरीमभिः तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवि इव चक्षुः आततमित्याततं ध्रुवा असि पृथिवी सहस्ववर्धन्यतः स्यूता देवेभिः अमृतेन येति अगाः याः ते अग्ने सूर्ये रुचः उद्यत इत्युतो यतः दिवम् आतन्वन्ति आतन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः रुचे जनाय नः कृधियाः वः देवाः
सूर्ये रुचः गोषु अश्वेषु याः रुचः इन्द्र अग्नि इतीन्द्र अग्नि ताभिः सर्वाभिः रुचं नः धत्ता बृहस्पते विराटिति विराट् ज्योतिः अधारयते सम्राटिति सम्राट् ज्योतिः अधारयते स्वराटिति स्वराट् ज्योतिः अधारयत् अग्ने युक्ष्व हि ये तव अश्वासः देवा साधवः अरं वहन्ति आशवः युक्ष्व हि देवहूतमानिति देवहूतमान् अश्वान् अग्ने रथेः इव नीति होदा पूर्व्यः सदः द्रप्सा च स्कन्धा पृथिवीम् अन्विदिद्याम् इमं च योनिम् अन्विदीयः च पूर्वः तृतीयं योनिम् अन्विदि सञ्चरन्तमिति संचरन्तं द्रप्सं जुहोमि अन्विति सप्त होत्राः अभूत् इदं विश्वस्य भुवनस्य आजिनम् अग्नेः वैश्वानरस्य च अग्निः ज्योतिषा ज्योतिष्मान् रुक्मः वर्चसा वर्चस्वान् से त्वा समितिद् स्रवन्ति सरितः न धेनाः अन्तः हृदा मनसा पूयमानाः हृदस्य धाराः अभीति चाकसीमि हिरण्ययः वेदसः मध्ये आसाम् तस्मिन् सुवर्णैति सुपर्णः मधुकृदिति मधुकृत् कुलायी भजन् आस्ते मधु देवताभ्यः तस्य आसते हरयः सप्त तीरे स्वधामिति स्वधां दुहानाः अमृतस्य धाराम् आदित्यं गर्भं वयसा समञ्जन्निति समञ्जन् सहस्रस्य प्रतिमामिति प्रतिमां विश्वरूपमिति विश्वरूपं परीति वृन्धि अरसा मा अभीति वृक्षः शतायुषमिति शता आयुषम् नुहि तीयमानः इमं मा हि गुंसीः द्विपादमिति द्विपादं पशूनां सहस्राक्षेति सहस्राक्ष मेधे येति चीयमानः अयम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीता पादस्य ध्राजिं वरुणस्य नाभिम् अश्वं जज्ञानं शरीरस्य मध्ये शिशं नदीनाम् हरिम् अद्रिबुद्धमित्यद्रिबुद्धम् अग्ने मा हि गुंसीः परमे व्योमन्निधिवि ओमन् इमं मा हि गुंसीः एकशभमित्येकशभं पशूनाम् अनिकृतं वाजिनं वाजिनेषु गौरम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीता अजस्रम् इन्दुम् अरुषं भुरण्यम् अग्निम् ईडे पूर्वचित्ताविति पूर्वचित्तौ नमोभिरिति नमः भिः सह पर्वभिरिति पर्वभिः ऋतुष इत्यर्तुषः कल्पमानः ग्रां मा हि गुंसीः अदितिम् विराजमिति विराजम् इमं समुद्रम् शतधारमिति शतधारम् उत्सवं यच्यमानमिति अच्छमानं भुवनस्य मध्ये घृतं दुहानाम् अदितिं जनाय अग्ने मा हि गुंसीः परमे व्योमन्निति होमन् गवयम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीता वरोत्रिं तुष्टुः वरुणस्य नाभिम् अभिं जिज्ञाना रजसः परस्माद् महीं साहस्रीम् असुरस्य मायाम् अग्ने मा हि गुंसीः परमे व्योमन्निति ओमन्ने इमाम् ऊर्णायं वरुणस्य मायां त्वचं पशूनां द्विपदामिति द्विपदां चतुष्पदामिति चतुःपदां तुष्टुः
प्रजानामिति प्रजानां समं धनित्रम् अग्ने माहिगुंसिः परमेऽप्यमन्निधिपि ओमन् पुष्ट्रम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीदा यः अग्निः अग्नेः तपसः अधीति जातः सोजादे पृथिव्याः उतवः दिवः परि येन प्रजा इति प्रजाः विश्वकर्मेति विश्वकर्मा व्यानडिति विआनडे तम् अग्ने हेडः परीति ते प्रणक्तु अजाहि अग्नेः अजनिष्ठ गर्भाद् सा वै अपश्यत् जनितारम् अग्रे तया आरोहम् आयन् उपेति मेध्यासः तया देवाः देवताम् अग्रे आयन् सरभम् आरण्यम् अन्विति ते दिशामि तेन चिन्वानः तनुवः नीति सीदा इन्द्र अग्नि इति इन्द्र अग्नि सपर्याद निरज्यन्ताः असव्यस्य भूरेः सहस्तमेति सह तमा सहसा वाजयन्तेति वाजायन्ता प्रेति निरज्यन्ता वसव्यस्य भूरेः सहस्तमेति सह तमा सहसा वाजयन्तेति वाजायन्ता प्रेति चर्षणिभ्य इति चर्षणिभ्यः वर्तना हवेषो प्रेति पृथिव्याः ऋचाथे इति दिवः च प्रेति सिन्धुभ्य इति सिन्धुभ्यः प्रेति गिरिभ्य इति गिरिभ्यः महित्वेति महित्वा प्रेति इन्द्राग्नि इति इन्द्र अग्नि विश्वा भुवना अदिति अन्या मरुतः यस्य हि क्षये पाथ दिवः विमहस इति विमहसः सः सुगोपातम इति सुगोपातमः जनः यज्ञैः वा यज्ञवाहस इति यज्ञ वाहसः विप्रस्य वामतीनां मरुतः शृणुताहमं श्रियसे एकं भानुभिरिति भानुभिः समिति मिमिक्षिरे ते रश्मिभिरिति रश्मिभिः ते ऋक्वभिरिति ऋक्वभिः
सुखादय इति सुखादयः ते वासीमन्त इति वासी मन्तः इस्मिनः अभीरवः निद्रे प्रियस्य मारुतस्य धाम्नः अवेति ते हेडः उदिति उत्तममित्युत्तमं कयानः चित्रः येति भवत् ऊति सदा वृध इति सदा वृधः सखा कया सजिष्ठया वृदा कः अद्य युङ्क्ते धुरिगाः ऋतस्य स्मीवतः भामिनः दुर्हृणायोनितिदुः हृणायोन् आसन्निशो नित्यासन् इशो न हृत्स्वास इति हृत्सो असः मयो भोनिति मयः भोन् यः येषां हृत्यां प्रणदत् सः जीवात् अग्ने नयां येति देवानां सं नः भवन्तु वाजे वाज इति वाजे वाजे अप्सित्यपसु अग्ने सधिः तव सः ओषधीः अन्विति रुध्यसे गर्भे सन् जायसे पुनः वृषा सोमद्युमानिति द्युमान् असि वृषा देव वृषव्रत इति वृषव्रतः वृषा धर्माणि दधिषे इमं मे वरुण तत् त्वायामि त्वं नः अग्ने सः त्वं नः अग्ने अपां त्वा ये मन्ने साधयामि अपां त्वा ओत्मन्ने साधयामि अपां त्वा भस्मन्ने साधयामि अपां त्वा ज्योतिषि साधयामि अपां त्वा अयने साधयामि अर्णवे सदने सीधा समुद्रे सदने सीधा सलिले सदने सीधा अपां क्षये सीधा अपां सधिषि सीधा अपां त्वा सदने साधयामि अपां त्वा सधस्थ इति सधास्थे साधयामि अपां त्वा पुरीशे साधयामि अपां त्वा योनो साधयामि अपां त्वा पाथसि साधयामि गायत्री छन्दः दृष्टभ छन्दः जगति छन्दः अनष्टविद्यनोत्सव छन्दः पङ्क्तिः छन्दः अयं पुरः भुवः तस्य प्राण इति प्राणः भौवायनः वसन्तः प्राणायनः गायत्री वासन्ती गायत्र्यै गायत्रं गायत्रात् उपागुंसरित्युपा अगुंसुः वागुंसोरित्युपा अगुंसोः त्रिवृत इति त्रिवृतः रथन्तरमिति रथं तरं रथं तरादिति रथं तरात् वसिष्ठः ऋषिः प्रजापतिगृहीतयेति प्रजापति गृहीतया त्वया प्राणमिति प्राणं गृह्णामि प्रजाभ्य इति प्रजाभ्यः अयं दक्षिणा विश्वकर्मेति विश्वकर्मा तस्य मनः वैश्वकर्मणमिति वैश्वकर्मणं ग्रीष्मः मानसः दृष्टुक् ग्रैष्मे दृष्टुवः ऐडम् ऐडात् अन्तर्याम इत्यन्तः यामः अन्तर्यामादित्यन्तः यामात् पञ्चदश इति पञ्चदशः पञ्चदशादिति पञ्चदशात् बृहद् बृहतः भरद्वाजः ऋषिः प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया मनः गृह्णामि प्रजाभ्य इति प्राजाभ्यः अयं पश्चात् विश्वव्यचा इति विश्वव्यचः तस्य चक्षुः वैश्वव्यचसमिति वैश्वव्यचसं वर्षाणि चाक्षुषाणि जगति वार्षि जगत्याः ऋक्षमं ऋक्षमात् शुक्रः शुक्रात् सप्तदश इति सप्तदशः सप्तदशादिति सप्तदशात् वैरोपं वैरूपात् विश्वामित्र इति विश्वामित्रः ऋषिः प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया चक्षुः गृह्णामि प्रजाभ्य इति प्रजाभ्यः इदम् उत्तरादित्युत्तरात् सुवः तस्य श्रोत्रं सौवं शरद श्रौत्री अनुष्टुभित्यनोस्तुभ शारदी अनुष्टुभ इत्यनोस्तुभः स्वारं स्वाराद् मंसी मंसिनः एकविगुंस इत्येकविगुंसः एकविगुंसादित्येक विगुंसाद् वैराजं वैराजात् जमदग्निः ऋषिः प्रजापतिगृहीतयेति
प्रजापति गृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्य इति प्रजाभ्यः इयम् उपरि मतिः तस्यै वाक् माति हेमन्तः वात्स्यायनः पंक्तिः हैमन्ती पंक्त्यै निधनवदिति निधनवत् निधनवत इति निधनवतः आग्रयणः आग्रयणात् तृणवत्रयस्त्रिगुंसाविति तृणव त्रयस्त्रिगुंसौ तृणवत्रयस्त्रिगुंसाभ्यामिति तृणव त्रयस्त्रिगुंसाभ्यां शाक्वररैवते इति शाक्वर रैवते शाक्वररैवताभ्यामिति शाक्वर ऐवताभ्यां विश्वकर्मेति विश्वकर्मा ऋषिः प्रजापति गृहीतयेति प्रजापति गृहीतया त्वया वाचं गृह्णामि प्रजाभ्य इति प्रजाभ्यः प्राची दिशां वसन्तः ऋतूनाम् अग्निः देवता ब्रह्म द्रविणं प्रवर्तते त्रयवर्त सोमः सः वो पंचदश वर्तनिरिति पंचदश वर्तनिः त्र्यभिरिति त्रि अभिः वयः कृतम् अयानां पुरोवात इति पुरः वातः वातः सानगः ऋषिः दक्षिणा दिशां ग्रीष्मः ऋतूनाम् इन्द्रः देवता क्षत्रं द्रविणं पंचदश इति पंचदशः सोमः सः वो सप्तदश वर्तनिरिति सप्तदश वर्तनिः द्वितीयवाट् इति द्वितीयवाट् वयः त्रेधा अयानां दक्षिणात् वात इति दक्षिणात् वातः वातः सनातन इति सनातनः ऋषिः प्रतीची दिशा वर्षाः ऋतूनां विश्वे देवाः देवता पीठे द्रविणं सप्तदश इति सप्तदशः सोमः सः वो एकविंशवर्तनिरित्येकविंश वर्तनिः त्रिवत्स इति त्रिवत्सः वयः द्वापरः अयानां पश्चाद्वात इति पश्चात् वातः वातः अहभूनः ऋषिः उदीची दिशां शरद ऋतूनां मित्रावरुणामिति मित्रावरुणो देवता पुष्टं द्रविणम् एकविंश इत्येकविंशः सोमः सः वो तृणववर्तनिरिति तृणव वर्तनिः तुर्यवाड् इति तुर्यवाड् वयः आस्कन्द इत्याह स्कन्दः अयानां उत्तरात् वात इत्युत्तरात् वातः वातः रत्नः ऋषिः ऊर्ध्वा दिशां हेमन्तशिशिरामिति हेमन्त शिशिरौ ऋतूनां बृहस्पतिः देवता वर्षः द्रविण प्रणव इति त्रिनवः सोमः सः वो त्रयस्त्रिगुंसवर्तनिरिति त्रयस्त्रिगुंसवर्तनिः वष्ठवादिति वष्ठवाद् वयः अभिभूरित्यभिभूः अयानां विश्वग्वात इति विश्वग्वातः वातः सुपर्ण इति सुपर्णः ऋषिः पितरः पितामहाः परे अवरे ते नः पान्तु ते नः अवन्तु अस्मिन् ब्रह्मण् अस्मिन् क्षत्रे अस्याम् आशिषीत्याशिषि अस्यां पुरोधायामिति पुरः धायाम् अस्मिन् कर्मण् अस्यां देवहूत्यामिति देवहूत्यां श्रेयोपसीय आयत्सम्भोदं भूतं चित्रकेतप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादभग्रस्तपल्नभिदपल्ने रोचनो रोचमान शोभन शोभमान कल्याणः
ఈ అలమేల్ మంగా గుట్టుగలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగా గుట్టుగలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈ అలమేల్ మంగా గుట్టుగలదానికి కోరికే
దేవయోనిరితి ధ్రువా యోనిః ధ్రువా అసి ధ్రువాం యోనిం ఏతి సీదాసాధ్యాఖ్యస్య కేతుం ప్రథమం పురస్తాద్ అశ్వినా అధ్వర్యో ఇతి సాధయతాం ఇహ వాసే దక్షే దక్షవిదేతి దక్షవితా ఇహ సీదా దేవత్రేతి దేవాత్రా పృథివీ బృహదీరరాణా శ్వాసస్థేతి సో ఆసస్థా తనువాసమితి విషస్వా పితా ఇవ యేధి సోనవే ఏతి సుసేవేతి సోసేవా అశ్వినా అధ్వర్యో ఇతి సాధయతాం ఇహ త్వా కులాయిని వసుమదీతి వసుమది వయోధా ఇతి వయః ధాః రయిం నః వర్ధ మహులం సువీరమితి సువీరం यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्या प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి కుంభముల కొమ్మకును కుంభరాశి చెలగు హరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పై ఎద చేడకు మకర రాశి కన్నె పాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులా రాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి
రాశి ఆముకొను నొరపుల మెరయు అతివకు వృషభ రాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి కోమల పూచి గురుమోవి కోమలికి మేష ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।